नमः तोष्टाय नमः स्तविष्टाय नमः स्तविदाय नमः ध्रुवाय नमः ग्रहाय नमः शाश्वताय नमः कृष्णाय नमः रोहिताक्षाय नमः प्रतर्तनाय नमः प्रभुताय नमः त्रिलोकब्राह्मणाय नमः पवित्राय नमः मङ्गलावश्माय नमः ईशानाय नमः प्राणदाय नमः प्राणाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः प्रजापतये नमः हिरण्यगर्भाय नमः भूगर्भाय नमः माधवाय नमः मधुराय नमः ईश्वराय नमः विक्रमाय नमः तन्मये नमः मितव्यय नमः विक्रमाय नमः क्रमानन्तमाय नमः रसाय नमः कृतज्ञाय कृतये नमः आत्मवते नमः सूर्यशाय नमः शरणाय नमः शरणाय नमः शुद्धशरण प्रजा भवान् वाण्य नमः संशरण व्याधाय नमः प्रतिदाय नमः सुदर्शनाय नमः जाय नमः सर्वशरण सिद्धाय नमः सिद्धाय नमः सर्वादाय नमः उच्चताय नमः शाकवे नमः अमयात्मने नमः सर्वगमे सिद्धाय नमः वशवे नमः वशमेन नमः सत्याय नमः समाधाय नमः समिताय नमः समाय नमः अमोघाय नमः अमोघाय नमः पुण्डरीकाक्षाय नमः वृषकर्मणे नमः वृषाकृते नमः रुद्राय नमः बहुशेषाय नमः भुभवे नमः विश्वे नमः शुचिसवशाय नमः अमृताय नमः शाश्वतस्थानवे नमः परार्वाय नमः आत्मवशे नमः सर्वज्ञाय नमः सर्ववेदाय नमः भानवे नमः विश्वशनाय नमः विश्वक्षणाय नमः जगदाय नमः वेदाय नमः वेदवेदाय नमः अव्यङ्गाय नमः वेदाय नमः वेदवेदाय नमः कवये नमः लोकाध्यक्षाय नमः सुराध्यक्षाय नमः धर्माध्यक्षाय नमः कृताकृताय नमः चतुरात्मने नमः चतुर्विवाहाय नमः चतुर्दष्टाय नमः चतुर्भुजाय नमः भ्राष्ट्राय नमः भूताय नमः भौताय नमः श्रेष्ठाय नमः जगदादिजाय नमः अनगाय नमः विजयाय नमः जिताय नमः विश्वेन नमः पुनर्वशवे नमः उपेन्द्राय नमः पावनाय नमः पापजाय नमः अमोघाय नमः शुचाय नमः ऊर्जिताय नमः अत्यन्ताय संग्रहाय नमः सर्गाय नमः त्रिदात्मने नमः नियमाय नमः यमाय नमः वेद्याय नमः वैद्याय नमः सदैवाय नमः धिरण्याय नमः माधवाय नमः मधवे नमः अतीन्द्रियाय नमः महामाय नमः मोक्षाय नमः महाबलाय नमः महाभुजाय नमः महावीर्याय नमः महाशय नमः महादिजाय नमः अनिर्देश बपुषाय नमः श्रीमदाय नमः अमयात्मने नमः महातीर्थाय नमः महेश्वासाय नमः महेवचनाय श्रीनिवासाय नमः सर्वाङ्गताय नमः अनिरुद्धाय नमः शिवानन्दाय नमः गोविन्दाय नमः गोविन्दाय नमः मरीचाय नमः दमनाय नमः हंसाय नमः सुवर्णाय नमः जगत्तमाय नमः हिरण्यनाभाय नमः सुतपशाय नमः पद्मनाभाय नमः कृतपदाय नमः अमृत्यवे नमः सर्वदृशाय नमः सिंहाय नमः सन्धात्रे नमः सन्धिपदाय नमः श्रेयाय नमः अजाय नमः तुलगणाय नमः शास्त्राय नमः विश्वगुणाय नमः सुरराय नमः गुरविगुरुत्तमाय नमः धाम्याय नमः सत्याय नमः सत्यपराक्रमाय नमः निवेशाय नमः अन्वेषाय नमः स्वर्गाय नमः वाचस्पताय नमः उदाराय नमः अग्रण्याय नमः ग्रामण्य श्रीमदय न्याय नमः नियताय नमः समयाय नमः सहस्रमूर्धन्य नमः विश्वात्मने नमः सहस्राक्षाय नमः सहस्रपते नमः आवर्तनाय नमः निवृत्तत्मने नमः संप्रीताय नमः संप्रवर्तनाय नमः असंवर्तकाय नमः वर्ण्ये नमः अनिलाय नमः धरणीधराय नमः स्पृशाय नमः शून्यात्मने नमः विश्वसिताय नमः विश्वभुक्वे नमः सत्कर्ताय नमः सत्कृताय नमः साधवे नमः जन्मे नमः नारायणाय नमः नारायण नमः संख्याय नमः अप्रमेयात्मने नमः विशिष्टाय नमः शिष्टकृताय नमः सुजाय नमः सिद्धार्थाय नमः सिद्धसङ्कल्पाय नमः सिद्धिदाय नमः सिद्धिसाधनाय नमः वृषाय नमः वृषभाय नमः वृषभाय नमः वृषपर्वणे नमः विपदराय नमः वर्धनाय नमः वर्धमानाय नमः विभक्ताय नमः सुचिसागराय नमः सुभुजाय नमः दुर्धराय नमः वाग्विने नमः महेन्द्राय नमः वसुधाय नमः वसवे नमः नैकरूपाय नमः बृहद्रूपाय नमः श्रीविष्णाय नमः प्रकाशनाय नमः ओजस्ज्योतिधाराय नमः प्रकाशात्मने नमः प्रतापाय नमः रिद्धाय नमः पष्टाक्षराय नमः मंत्राय चंद्रशवे नमः भास्करते नमः अमृताम शुद्धभवाय नमः भारवे नमः समिन्द्राय नमः सुरेशाय नमः औषधाय नमः जगदशदेवे नमः सदाधर्मपराक्रमाय नमः भूतवैभवण्डाय नमः पवनाय नमः पावनाय नमः अनदाय नमः कामनाय नमः कामदृताय नमः कान्ताय नमः कामाय नमः कामप्रदाय नमः कामप्रभय नमः युगधराय नमः युगवर्धनाय नमः नैकमाय नमः महाजनाय दृश्याय नमः व्यक्तरूपाय नमः सहस्रजिताय नमः अनन्तजिताय नमः इष्टाय नमः शिष्टाय नमः शिष्टाय नमः शिखण्डाय नमः शिष्टेष्टाय नमः शिखण्डिनाय नमः नौशाय नमः वृषाय नमः वृषाकपये नमः क्रोधाय नमः क्रोधकाय नमः कर्ताय नमः विश्वभावाय नमः ऐधराय नमः अच्युताय नमः प्रतिदाय नमः प्राणाय नमः प्राणदाय नमः वासवनुजाय नमः अपावनिजाय नमः अधिष्ठानाय नमः अप्रपदाय नमः प्रतिष्ठाय नमः स्कन्दाय नमः स्कन्दधराय नमः धुर्याय नमः वरदाय नमः वायुवाहनाय नमः वासुदेवाय नमः वेदवानाय नमः आदिदेवाय नमः वृन्दाय नमः अशोकाय नमः ताराय नमः ताराय नमः सूर्याय नमः सौराय नमः धनुष्वराय नमः अनुकूलाय नमः शतावर्ताय नमः पद्मने पद्मनिरीक्षणाय नमः पद्मनाभाय नमः अरविन्दाक्षाय नमः पद्मगर्भाय नमः शरीरभृताय नमः महर्दे नमः वृद्धाय नमः वृद्धात्मने नमः महाक्षाय नमः गरुडध्वजाय नमः अतुलाय नमः सर्वाय नमः भीमाय नमः सम्यज्ञाय नमः हरिहराय नमः सर्वलक्षण लक्षणाय नमः लक्ष्मीपताय नमः शब्दजाय नमः वृक्षाय नमः वृक्षराय नमः रोहिताय नमः मार्गाय नमः हिरवे नमः दामोदराय नमः स्वाहाय नमः महेन्द्राय नमः महाभागाय नमः देवताय नमः अमदशनाय नमः उदोवाय नमः क्षोभाय नमः देवाय नमः श्रीगर्भाय नमः परमेश्वराय नमः करुणाय नमः कारणाय नमः कर्तनाय नमः विकर्ताय नमः गानाय नमः गुहाय नमः विवशाय नमः विवष्टाय नमः षष्ठाय नमः स्थानदाय नमः ध्रुवाय नमः परवरदाय नमः परमस्पष्टाय नमः तुष्टाय नमः पुष्टाय नमः सुभिक्षणाय नमः रामाय नमः वीरमाय नमः धीरताय नमः मार्गाय नमः न्यायाय नमः नयाय नमः अनयाय नमः विद्याय नमः शक्तिपदां सुशाय नमः धर्माय नमः धर्मदूताय नमः वैकुण्ठाय नमः पुरुषाय नमः प्राणाय नमः प्राणदाय प्राणवाय नमः प्रथवे नमः हिरण्यगर्भाय नमः शत्रुघ्नाय नमः व्याप्तवे नमः वायवे नमः दक्षिणाय ऋतवे नमः सुदर्शनाय नमः कालाय नमः प्रविष्टाय नमः परिग्रहाय नमः उग्राय संवत्सराय नमः दक्षिणाय विश्रामाय नमः विश्वदक्षिणाय नमः विस्ताराय नमः स्थावर स्थावणाय नमः स्थाणवे नमः प्रमाणाय नमः विजयाप्रियाय नमः अर्थाय नमः अनर्थाय नमः महाकोशाय नमः महाभोगाय नमः महादानाय नमः अन्यपीठाय नमः स्तभिष्टाय नमः अभुपीठाय नमः धर्मयुगाय नमः महामघाय नमः नक्षत्रनियमाय नमः नक्षत्रनियमाय नमः नक्षत्रणे नमः क्षमाय नमः क्षमाय नमः समयाय नमः यज्ञाय नमः यज्ञाय नमः यज्ञाय कृतवे नमः शताय नमः शताङ्गताय नमः सर्वदर्शिने नमः निवृत्तात्मने नमः सर्वज्ञान ज्ञानोत्तमाय नमः सुव्रताय नमः सुमुखाय नमः सूक्ष्माय नमः सुगताय नमः सुगताय नमः सुहृदाय नमः मनोहराय नमः चित्तप्रदाय नमः वीरवाय नमः वितरणाय नमः स्वपनाय नमः स्वापसाय नमः व्यापिने नमः नैकात्मने नमः नैककर्मकृते नमः वत्सराय नमः वत्सराय नमः वत्सिने नमः रत्नगर्भाय नमः धनेश्वराय नमः धर्मकुपे नमः धर्मकृते नमः धारणे नमः सत्याय नमः अक्षराय नमः अक्षराय नमः असत्याय नमः अक्षराय नमः अभिज्ञाताय नमः सहस्रसाय नमः विधाताय नमः कृतलक्षणाय नमः गौस्तये नमः सत्यस्थाय नमः सिंहाय नमः भूतमेश्वराय नमः आदिदेवाय नमः महादेवाय नमः देवशाय नमः देवराजाय नमः गुरवे नमः उत्तराय नमः गुपताय नमः गोप्ताय नमः ज्ञानिगम्याय नमः पुरातनाय शरीर भूतप्रेताय नमः कविनाय भूरिदक्षिणाय नमः सोमपाय नमः अमृताय नमः पुरुषिताय नमः पुरुषोत्तमाय नमः विनयाय नमः जयाय नमः सत्यसन्धाय नमः दासाय नमः सत्वतापताय नमः जीवाय नमः विनयताय नमः साक्षिणाय नमः मुकुन्दाय नमः अमितविक्रमाय नमः अम्भोनिधये नमः। अनंतात्मने नमः मोदतस्याय नमः अंतकान अजाय नमः हराय नमः स्वाभावाय नमः जितविदाय नमः प्रभजनाय नमः आनंदाय नमः नंदनाय नमः नंदाय नमः सत्यधर्मणे नमः त्रिविक्रमाय नमः हर्षाय नमः कपिलाचार्याय नमः कृतज्ञाय नमः त्रिपदाय नमः त्रिपदाय नमः त्रिदशाध्यक्षाय नमः हास्यकाय नमः कृतान्तराय नमः महाबलाय नमः गोविन्दाय सुसेनाय नमः कनकांगदाय नमः गुह्याय नमः गभीराय नमः गानाय नमः गुप्ताय नमः चक्रधराय नमः वेदसाय नमः स्वांगाय नमः असदाय नमः कृष्णाय त्रिणाय नमः संकर्षणाय नमः अच्युताय नमः वरुणाय नमः भिक्षाय नमः पुष्कराक्षाय नमः महामनसाय नमः भगवते नमः भगवन्ते नमः आनन्दाय नमः परमाय नमः हलायुधाय नमः आदित्याय नमः ज्योतिरादित्याय नमः सैष्णवे नमः गतिसत्तमाय नमः सुदर्शनाय नमः खण्डपरशवे नमः दारुणाय नमः द्रविण प्रदान दिवस्पृशेन सर्वदृशेन व्यासेन वाचस्पतेन अयोनिजान त्रिसाम्येन सामगान साम्येन निर्माणेन पेशदान पेशेन सन्दासेन समान शान्तनिष्ठाय नमः शान्तये नमः परायण सुभाग्यन सत्यदान षष्ठेन कुमारेण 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 समर्थेन वृषभेन मणिवैदेन वितमेन संक्षेत्रेण शबरेण श्रीवत्स श्रीवार श्रीवत्स उच्चजन्म श्रीवासन श्रीपदेन श्रीमतावर श्रीधर श्रीसार श्रीनिवासान श्रीविदेन श्रीभवन श्रीधरन श्रीकरान श्री श्रीमदेन लोकत्रय शर्म स्वक्षान शृंगार शृंगार शतानंदान नंदिजन ज्योतिगणेश्वरान विजितत्वनेन विधेयत्वनेन सत्कृतेन संसारम उद्रिण समर्थचक्षुषेण अनिशान शाश्वतस्थिताय नमः भूषयाय भूषणाय भूताय नमः विशोकाय नमः सुगणासदाय अर्चिस्पदाय नमः अर्चितानां कुम्भाय विश्वदानाय विश्वदानां अनिरुद्धानां अप्रतिरथानां प्रद्युम्नां अमित विक्रमाय कालवेन सौर्येण सूर्येण सूर्येण केशवाय नमः केशवेन हरे नमः जीवमान कामलाय कामेन कान्ताय कृतकाय अनिरुद्धे भूषणाय केशवे विरान अनंतान धनजयाय ब्रह्मण्याय नमः ब्रह्मणे ब्रह्मणेन ब्रह्मणेन ब्रह्मवेदाय ब्रह्मविदेन ब्रह्मणेन ब्रह्मणप्रियाय महाकर्मण महाकर्मण महाभूषणाय महोदकाय महाकृतनाय महाप्रियाय नमः स्तोत्राय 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 रणव्याय पूर्णाय पुरेतन पुण्याय पुण्यकृतेन पुण्यकृतेन अनामयाय मनुतवान त्रितकान वसुदेशन वसुदेशन वसुदान वासुदेवान वसुवेन वसुवेन अभिषेण सद्गतेन सत्कृतान सद्भूतेन सत्परायणेन सुरेशन वीरशेषन सन्निवासान सुयमनेन भूतवासन वासुदेवान सर्वासनीयान अनदानं तर्पणेन तर्पदानं तृप्तानं क्रुधानं अपराजितेन विश्वमूर्तेन महामूर्तेन तीर्थमूर्तेन अमर्तिमतेन अनेकमूर्तेन अव्यक्तानं शतमूर्तेन शताननं एकानं एकानं सायनं कायनं कायनं शिवेन गदनं तदं पदं तदं लोकवदनेन लोकनाथानं माधवानं भक्तवत्सलाय नमः सुवर्णवर्णामि सुवर्णवर्णामि हेमङ्गानं वरङ्गानं चन्दनाङ्गितनं विरगणं विषमानं शून्यानं धृतशजनं आचरानं चरानं अमनेन मानदानं मान्यं लोकस्वामिनं त्रिजगतजनं श्वेतजनं मेदजनं मेदजनं धन्यनं सत्यमेदजनं धरधरानं तेजविषाणं समसतवितमानं प्रग्रहानं निग्रहानं प्रग्रहानं विसंगानं गदागदानं चतुर्मूर्तिं चतुर्भावेन चतुर्विभान चतुर्गतेन चतुरात्मनं चतुर्भावान चतुर्वेदवेदिनं एकपदेन समवर्धनं निवृत्तनेन दुर्जनं दुर्विक्रमानं दुर्लभानं दुर्गमानं दुर्गानं दुर्भाषानं दुराभाषानं दुरालेखनं शुभाङ्गानं शुभाङ्गानं लोकसारङ्गानं सुतन्तवेनं तन्तवर्धनं इन्द्रकर्मणेन महाकर्मणेन चित्रकर्मणेन।